यच्छरूपं दश दिशि विदितं भूमिकम्पायमानम् संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बम् दं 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 दीर्घकायं विकृतनखमुखं चोर्ध्वरोमं कराळम् पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालम् रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकराळम् घं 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 घोषघोषं खग खग खटितं गर्जरं घोरनादम् कं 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 कालपाशं धृक धृक धृकितं ज्वालितं कामदाहम् तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालम् लं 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 वदन्तं ललितं दीर्घजिह्वाकराळम् धुं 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 धूम्रवर्णं स्फुटविकटमुखं भास्करं भीमरूपम् रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं कराळम् नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालम् वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तम् खं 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 खड्गहस्तं